ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषुः शिवतमा शिवम् बभूवते धनुः शिवासरव्यायातवतया नो रुद्रमृडय याते रुद्रशिवा तनोरघोरापापकासिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसे यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असद अध्यवोचदरि भक्ता प्रथमो दैव्याभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभुत बभ्रुस्सु मङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेणैमहे असव्योपसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्तयिषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते जुधे निशीर्य शिल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूता अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्त्व विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिने नानाम् पतये नमो नमो हरिकेशायोपभीतिरे पुष्टानाम् पतये नमो नमो भवस्य हेचै जगताम् पतये नमो नमो रुद्राय तथाविरे क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतेनाम् पतये नमो नमः पुत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्थेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो नमो निचेरवे परिचयारण्यानाम् पतये नमो नमः सृकाविभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रवृन्दानाम् पतये नमो नमः उष्णेक्षिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाविभ्यश्च वो नमो नम आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानि
प्राणेभ्यश्च वो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः आव्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमः उगणाभ्यस्तृगुम्हरीभ्यश्च वो नमो वृच्छेभ्यो कृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च पिबिष्ठाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः गुर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुचेनाय च आशुरथाय च नमः सोराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्टवे च प्रमुर्षाय च नमो दूताहि च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तेष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वर्थ्याय नमः काट्याय च नीप्याय च नमः सोज्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः गीत्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओम् हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वथाय च दूरे वथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः शिष्याय च पेन्याय च नमः शिखत्याय च प्रभाख्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंसिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो ह्रय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्ण्याय च सूर्याय च नमः पर्ण्याय च पर्णसज्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आख्यदे च प्रख्यदे च नमो भक्तिरिकेभ्यो देवानागुंहृदयेभ्यो नमो भिक्षेणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिहतेभ्यो नमः आमीभत्केभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीललोहिता
येषाम् पुरुषाणाम् येषाम् वसूनामाभिर्मा रोमो येषाम् किञ्चनामवतो या ते रुद्र शिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजेवसे इमागुम् रुद्राय तमसे कपर्दिने क्षेद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन् अनातुरम् मृडानो रुद्रोतनो मयस्कुभिक्षेद्वीराय नमसा विधेमते यश्चञ्जयोश्च मनुरायजेऽपि ततदस्यामतवरुद्रप्रणीतौ मानो महातमतमानो अर्धकम् मानवुक्षन्तमतमानवुक्षितम् मानो वधे पितरम् भोत मातरम् प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुषुमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधिर्विष्मन्तो नमसा विधेमते आराते गोग्नभुतपूरुषज्ञे क्षयद्वीराय सुम्नभस्मेते अस्तु रक्षा च नो अथिजदेव ब्रूह्यराजनः शर्म यच्छद्रुवाः स्तुहि श्रुतम् गर्त सदम् विमानम् मृगन्न भेवमुपहर्तृमुग्नम् मुडाचरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिर्खायोः नमस्तिरामगवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृळया मेढुस्तमशिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचर पिनाकम् बिभ्रदागहि विक्रीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेतयोऽन्यस्मन्निपवन्तु ताः सहस्राणि सहस्रदा बाह्वोस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृधे सहस्राणि सहस्रसो ये रुद्राधिभूम्याम् तेषागुम् सहस्रयोजने बधन्वानि तन्मसि अस्मिन् महच्चर्णवे एन्तरिक्षे भवा अथि नीलग्रीवासि दिगन्ठाः सर्वा धक्षमाचराः नीलग्रीवासि दिगन्ठादिवगुम् रुद्रावपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विभजन्ति मात्रेषु विपतो जनानो ये पथाम्बतिरक्षय ऐलपुरायव्युधः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्याम् ये अन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिष्टस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेदशोदे चेदशोर्त्वास्तेभ्यो नमस्ते नो मुडयन्तु तेयम् विष्णो यश्च नो द्वेषितम् भोजम् भेददामि त्र्यम्बकम् विजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारकबन्धनार्मुक्षोर्मुक्षे यमामृतात् यो रुद्रो अग्नो यो अप्स्वयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि स्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौमनसाय रुद्रम् नमो भिर्देवमसुरम् दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शरः एते सहस्रमैतम् पाशामूर्चो मर्चाय हन्तवे तान्यज्ञस्य माया सर्वानवययामहे मूर्च्छवे स्वाहा मूर्च्छवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रोमा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम सर्वापमृत्युर्नस्य द्वायुर्वर्धताम् ॐ शान्तिः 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 हरिः ओम् अग्ना विष्णो स्वजोषसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रशवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे श्रुश्च मे
चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथमा च मे वर्ष्मा च मे दाघृया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे बोधश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मवेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च मरद्धं च मरद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सेञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वशश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे श्रूश्च मे प्रसूश्च मे शीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे रामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे सोषा च मे सुदिनं च मे रूक्ष मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिज्यं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे भूयवाश्च मे अन्नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नेवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीर्षं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे विरुधश्च मवोषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे स्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे जौश्च म इन्द्रश्च म दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेऽधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रं च मे मन्दी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म रथग्रहाश्च मे दिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाद्यवतश्च मे हारियोजनश्च मे
इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे स्रुवश्च मे शवसाश्च मे ग्रावाणश्च मे स्वरवश्च मवपरवाश्च मे धिशवने च मे द्रोणकलशश्च मे वायुव्यानि च मे पूतभृत्य माधवनीयश्च म आग्नेयेन्द्रम् च मे हविर्धानम् च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचसाश्च मे वृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिशिश्च मे जौश्च मे शक्वरी रङ्गुलयो दिशश्च मे यज्ञेन कल्पना वृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरतम् च मे व्रतम् च मे वृष्ट्या बृहद्रन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्सा च मे त्रयविश्च मे त्रयवी च मे दित्यवा च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावीति च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवा च मे तुर्यौही च मे पष्टवा च मे पष्टौही च मे उक्षा च मे वसा च मर्षभश्च मे देहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुस्त्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुष्टश्च मे अष्टा च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च यस्तेस्यान्त्यायनस्यान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनिर्बृहस्पतिरुक्था मदानि सेगुंसि षद्विश्वे देवासो उक्तवाच पृथिवी मातर्माहि गुंसेर्मधुमनिश्चे मधुजनिश्चे मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुज्जासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 हरिः ओम् यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिरिक्तम् यत्किञ्चिदाभिर्गेर्भिरुदीरयेत् सर्वम् श्रीपरमेश्वरार्पणमस्तु మంత్రపుష్పం ఓం ధాతా పురస్తాద్యముదా జహార శక్రప్రవిద్వాన్ ప్రతశ్చతస్రః తమేవం విద్వానమృతైః భవతే నాన్యః పంథా అయనాయ విద్యతే సహస్రశీర్షం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వన్నారాయణం దేవమక్షరం పరమం పదం విశ్వతః పరమాన్ నిత్యం విశ్వన్నారాయణగుం హరిం విశ్వమేవేదం పురుషస్తద్విశ్వముపజీవతే పతిం విశ్వస్యాత్మేశ్వరగుం శాశ్వతగుం శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణః పరః నారాయణ పరం బ్రహ్మతత్వం నారాయణః పరః నారాయణ పరో ధ్యాతా ధ్యానం నారాయణః పరః
यश्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिः च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यथोमुखम् अथो निष्ट्यापि तस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलम् भाते विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् वत्याकोशसन्निभम् तस्यान्तेषु सरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः स्वाग्रभुग्युवजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादनमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्धा व्यवस्थितः नीलतो यतमध्यस्तादुज्ज्वल्लेके भास्वरा नीवारशोकवत्तन्वी पीता वा स्वच्चणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म शिव सह ऋष्येन्द्र सोऽक्षर परमस्वराट् योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनम् वेद आयतनवान् भवते आपो वा अग्निरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनम् वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते असंवैतपन्नपामायतनम् आयतनवान् भवते यो मुष्यतवत आयतनम् वेद आयतनवान् भवते आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनम् वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनम् वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनम् वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यः संवत्सरस्यायतनम् वेद आयतनवान् भवते आपो वै संवत्सरस्यायतनम् आयतनवान् भवते एवम् वेद यो त्वनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठते किम् तद्विष्णोर्बलमाहुः कादिप्तिक्यम् परायणम् एको यद्धारयद्देवः रेजते रोदसे बुभे पाताद्विष्णोर्बलमाहुः अक्षराब्धिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानाम् गर्भमादेयः पुमानो इतस्य क्रतुम् सूर्यगतम् चन्द्रमसेर्सङ्कृधे वारादम् जनयाग्रेऽग्निम् एकोर्द्रमुच्यते
राजाधिराजाय प्रसंह्य साहिने नमो भयं वै श्रवणाय कुर्महे समे कामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःशरदिभूतेषु गुहायाम् विश्वमूर्तिषु त्वम् यज्ञस्त्वम् वषट्कारस्त्वमिन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मः त्वम् प्रजापतिः त्वम् तदापः पोजोधीरसोऽमृतम् ब्रह्मभूर्भुवत्सवरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिव प्रतटकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतुम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम्।